महायोगेतन सहदाय नमो नमः स्वाहा। देवताभ्यः महायोगेतन सहदाय नमो नमः स्वाहा। देवताभ्यः महायोगेतन सहदाय नमो नमः स्वाहा। देवताभ्यः महायोगेतन सहदाय नित्यमेव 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 नमो नमः स्वाहा। देवताभ्यः महायोगेतन नमः सहदाय नित्यमेव नमो नमः स्वाहा। अनेन कृतेन होमेन जजमानस्य समस्त पितृदेवता प्रियन्ता नमः। ओम श्री महागणाधिपतये नमः स्वाहा। ओम श्री महागणाधिपतये नमः स्वाहा। लक्ष्मीनारायणाभ्यां नमः स्वाहा। उमामहेश्वराभ्यां नमः स्वाहा। वाणीहिरण्यगर्भाभ्यां नमः स्वाहा। हृदय पुरंदराभ्यां नमः स्वाहा। माता पिता चरणकमलेभ्यो नमः स्वाहा। इष्टदेवताभ्यो नमः स्वाहा। कुलदेवताभ्यो नमः स्वाहा। ग्राम देवताभ्यो नमः स्वाहा। स्थान देवताभ्यो नमः स्वाहा। वास्तु देवताभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो ऋषिभ्यो नमः स्वाहा। सर्वेभ्यो तीर्थेभ्यो नमः स्वाहा। ओम श्री गंगादिभ्यो नमः स्वाहा। ओम श्री गंगादिभ्यो नमः स्वाहा। ओम श्री गंगादिभ्यो नमः स्वाहा। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा स्वाहा। अनेन कृतेन होमेन सर्वेभ्यो देवेभ्यो प्रियन्तां। अभी आप डालेंगे जैसे भैया ने डाला था ना सामग्री बनता है। प्रजापते स्वाहा। इदं प्रजापते इदं ब्रह्म। ओम अग्ने स्वाहा। इदं अग्ने इदं ब्रह्म। इन्द्राय स्वाहा। इदं इन्द्राय इदं ब्रह्म। ओम सोमाय स्वाहा। इदं सोमाय इदं ब्रह्म। ओम भूय स्वाहा। इदं अग्ने इदं ब्रह्म। ओम भूय स्वाहा। इदं अग्ने इदं ब्रह्म। ओम सूर्य स्वाहा। इदं सूर्य इदं नमः। यथा भवान् प्रागणम् अवचुं वारणं वैतद्यो दातानां शान्ति भवतु शान्ति पुष्टि तुष्टे सुख शांति वरदो भवः। खड़े होना, खड़े हो जाओ। एक एक पेड़ बनाना आपको जगह जगह।